ગાજે કાંઈ ત્રાંબાડું ને ઢોલ. વાગે વાગે ઢોલીડાના ઢોલ. એવી હો રે હરણાયું માડી તારા મંદિરે હોજી. એવી હો રે હરણાયું માડી તારા મંદિરે હોજી. गणानां त्वा गणपतिगं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम्। महागणाधिपतये नमः। अथ चण्डीकवचम्। श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुभ्यो नमः। श्रीकुलदेवतायै नमः। अविघ्नमस्तु। ॐ नारायणाय नमः। ॐ नारायणरोत्तमाय नमः। ॐ सरस्वतीदेव्यै नमः। ॐ वेदव्यासाय नमः। अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषिः, अनष्टुप्छन्दः, चामुण्डा देवता, अङ्गन्यासोक्तमातरो बीजम्, दिग्बन्धदेवतास्तत्त्वम्, श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ यद्गुह्यम् परमल्लोके सर्वरक्षाकरन्द्रणा यन्न कस्यचिदाख्यातम् तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतमम् विप्र सर्वभूतोपकारकम्। देव्यास्तु कवचम् पुण्यम् तच्छृणुष्व महामुने। प्रथमम् शैलपुत्रीति द्वितीयम् ब्रह्मचारिणी तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमम् स्कन्दमातेति षष्ठम् कात्यायनीति च सप्तमम् कालरात्रिश्च महागौरीति चाष्टमम् नवमम् सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तो शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणम् गताः। न तेषाम् जायते किञ्चिदशुभम् रणसङ्कटे नापतन्तस्य पश्यामि शोकदुःखभयम् नहि। यैस्तु भक्त्या श्रुता नूनम् तेषाम् सिद्धिः प्रजायते। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोपशोभिताः। दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः। शङ्खम् चक्रम् गदाम् शक्तिम् हलम् च मुसलायुधम् खेटकम् तोमरम् चैव परशुम् पाशमेव च कुन्तायुधम् त्रिशूलम् च शारङ्मायुधमुत्तमम्। देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थम् देवानाम् च हिताय वै। महाबले महोत्साहे महाभयविनाशिनी त्राहि माम् देवि दुष्प्रेक्षे शत्रूणाम् भयवर्धिनि। प्राच्याम् रक्षतु मामैन्द्रे आग्नेयामग्निदेवता दक्षिणेव तु वाराही नैरत्याम् खड्गधारिणी प्रतीच्याम् वारुणी रक्षेद्वायव्याम् मृगवाहिनी उदीच्याम् रक्ष कौबेरी ईशान्याम् शूलधारिणी ऊर्ध्वम् ब्रह्माणी मे रक्षेदधस्ताद्वैष्णवी तथा। एवम् दश दिशो रक्षेच्चामुण्डा शववाहना। जया मे अग्रतस्थातो विजयास्थातु पृष्ठतः। अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखाम् मे द्योतिनी रक्षेदुमा मूर्ध्नि व्यवस्थिता। मालाधरी ललाटे च भ्रुवो रक्षेत् यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके। शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी। कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायाम् सुगन्धा च उत्तरोष्ठे च चर्चिका। अधरे च मृतकला जिह्वायाम् च सरस्वती। दन्तान् रक्षत कौमारी कण्ठमध्ये तु चण्डिका। घण्टिकाम् चित्रघण्टा च महामाया च तालुके। कामाक्षी च मुखम् रक्षेद्वाचम् मे सर्वमङ्गला। ग्रीवायाम् भद्रकाली च पृष्ठवंशे धनुर्धरी। नीलग्रीवा बहिः कण्ठे नलिकान्दलकूबरी। खड्गधारिण्यभो स्कन्धो बाहू मे वज्रधारिणी। हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीस्तथा। नखाञ्छूलेश्वरी रक्षेत् कुक्षो रक्षेन्नलेश्वरी। स्तनो रक्षेन्महालक्ष्मीर्मनः शोकविनाशिनी। हृदयम् ललिता देवी उदरम् शूलधारिणी। नाभौ च कामिनी रक्षेद् गुह्यम् गुह्येश्वरी तथा। कट्याम् भगवती रक्षेज्जानुनी विन्ध्यवासिनी। भूतनाथा च मेढ्रम् मे ऊरो महिषवाहिनी। जङ्घे महाबला प्रोक्ता सर्वकामप्रदायिनी। गुल्फयोर्नारसिंही च पादौ चामित तेजसी। पादाङ्गुली श्रीर्मे रक्षेत् पादाधस्तलवासिनी। नखान् दंष्ट्राः कराली च केशाश्चैवोर्ध्वकेशिनी। रोमकूपेषु कौबेरी त्वचम् वागीश्वरी तथा। रक्तमज्जावसामांसान्यस्ति मेधांसि पार्वती। अन्त्राणि कालरात्रिश्च पित्तम् च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा। ज्वालामुखी नखज्वाला अभेद्या सर्वसन्धिषु। शुक्रम् ब्रह्माणि मे रक्षेच्छायाम् छत्रेश्वरी तथा। अहङ्कारम् मनोबुद्धिम् रक्ष मे धर्मचारिणी। प्राणापानौ तथा व्यानम् समानो दानमेव च। यशः कीर्तिम् च लक्ष्मीम् च सदा रक्षतु वैष्णवी। गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके। पुत्रान् रक्षेर्महालक्ष्मीर्भार्याम् रक्षतु भैरवी। मार्गम् क्षेमकरी रक्षेद्विजया सर्वतस्थिता। रक्षाहीनम् तु यस्थानम् वर्जितम् कवचेन तु तत्सर्वम् रक्ष मे देवी जयन्ती पापनाशिनी। पदमेकम् न गच्छेत्तु यदीच्छेच्छुभमात्मनः। कवचेनावृतो नित्यम् यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः। यय्यम् कामयते कामम् तन्तम् प्राप्नोति निश्चितम्। परमैश्वर्यमतुलम् प्राप्स्यते भूतले पुमान्। निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान्। इदम् तु देव्याः कवचम् देवानामपि दुर्लभम्। यः पठेत् प्रेतो नित्यम् त्रिसन्ध्यम् श्रद्धयान्वितः। दैवी कला भवेत्तस्य त्रैलोक्येऽप्यपराजितः। जीवेद्वर्षशतम् साग्रमपमृत्युविवर्जितः। नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः। स्थावरम् जङ्गमम् वापि कृत्रियम् चापि यद्विषम्। आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। गोचराः खेचराश्चैव जलजाश्चोपदेशिकाः। सहजाः कुलजामालाः शाकिनी डाकिनी तथा। अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः। ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः। ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः। नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते। मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरम् वरम्। यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपे सप्तशतीम् चण्डीम् कृत्वा तु कवचम् पुरा। यावद्भूमण्डलम् धत्ते सशैलवनकाननम्। तावत्तिष्ठति मेदिन्याम् सन्ततिः पुत्रपौत्रिकी। देहान्ते परमम् स्थानम् यत्सुरैरपि दुर्लभम्। प्राप्नोति पुरुषो नित्यम् महामाया प्रसादतः। वाराहपुराणे हरिहर ब्रह्म विरचितम् देव्याः कवचम्। ॐ अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुर्ऋषिः, अनुष्टुप् छन्दः, श्रीमहालक्ष्मीर्देवता। श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। जय त्वं देवि चामुण्डे जय भूतापहारिणि जय सर्वगते देवी कालरात्रि नमोऽस्तु ते। मधुकैटभविद्रावी विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाश विधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवी चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि नरेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि द्विषो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सततं ये त्वामर्चयन्तीह भक्तितः। रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि देवि परं सुखम्। रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि द्विषतां नाशं विधेहि बलमुच्चकैः। रूपं देहि जयं देहि यशो देहि द्विषो जहि विदेहि देवि कल्याणं विधेहि परमां श्रियम्। रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरो रत्नानिघृष्टचरणैम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वद्भक्त्या त्वमम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचलसुतानाथ संस्तुते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरि। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि प्रचण्डदोर्दण्ड दैत्यदर्पनिषोदिनि। रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि भक्तजनोद्दाम दत्तानन्दोदयेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि पुत्रान् देहि धनं देहि सर्वकामाश्च देहि मे। रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशती सङ्ख्या वरमाप्नोति सम्पदा। इति श्रीमार्कण्डेयपुराणे अर्गलास्तोत्रम्। अस्य श्रीकीलकस्तोत्रमन्त्रस्य शिवर्षिः अनुष्टुप्छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थम् सप्तशती पाठाङ्गजपे विनियोगः। ॐ नमश्चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्धधारिणे। सर्वमेतद्विनायस्तु मन्त्राणामपि कीलकम् सोऽपि क्षेममवाप्नोति सततम् चाप्य तत्परः। सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतान्नित्यम् स्तोत्रमात्रेण सिद्ध्यति। न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते। विना जाप्येन सिद्धेत सर्वमुच्चाटनादिकम्। समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमाम् हरः। कृत्वा निमन्त्रयामास सर्वमेवमिदम् शुभम्। स्तोत्रम् वै चण्डिकायास्तु तच्च गुह्यम् चकारसः। समाप्तिर्न च पुण्यस्य तां यथा वन्यन्त्रणा। सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः। कृष्णायाम् वा चतुर्दश्यामष्टम्याम् वा समाहितः। ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति। इत्थम् रूपेण कीलेन महादेवेन कीलितम्। यो निष्कीलाम् विधायैन नित्यम् जपति सुस्फुटम्। स सिद्धः स गणः सोऽपि गन्धर्वो जायते वने। न चैवाप्यटतस्तस्य भयम् क्वापि हि जायते। नापमृत्यवशंयाति मृतो मोक्षमवाप्नुयात्। ज्ञात्वा प्रारभ्य कुर्वीत हि कुर्वाणो विनश्यति। ततो ज्ञात्वैव सम्पन्नमिदम् प्रारभ्यते बुधैः। सौभाग्याति च यत्किञ्चित् दृश्यते ललनाजने। तत्सर्वम् तत्प्रसादेन तेन जाप्यमिदम् शुभम्। शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः। भवत्येव समग्रापि ततः प्रारभ्यमेव तत्। ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः। शत्रुहानिः परो मोक्षस्तूयते सा न किञ्चनैः। भगवत्याः कीलकस्तोत्रम्। रात्रीति सूक्तस्य कुशिकऋषिः रात्रिर्देवता गायत्री छन्दः। श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठादो जपे विनियोगः। ॐ रात्री व्यख्यतायति पुरुत्रा देव्याक्षभिः विश्वा अधिश्रियोदिता पूर्वप्रा अमर्त्या निवतो देव्योद्वता ज्योतिषा बाधते तमाः निरुस्वसारमस्कृतोषसम् देव्यायति अपेदोहादते तमाः सा नो अद्य यस्या भयन्निधेयामन्न विक्ष्महे वृक्षेण वासतिम् वयाः निग्रामासो अविक्षत निपद्वन्तो निपक्षिणाः निःशेनादश्चिदर्थिनाः यावया वृक्यावृकैयवयस्ते नमोर्मे अथा नः सुतरा भव उपमापेऽपि शक्तमः कृष्णम् व्यक्तमस्थिता उषारुणे वयातया उपातेगा इवाकारम् वृणीष्वदोहितर्दिवः रात्रिस्तोमन्यजिज्ञुषे। श्री गणेशाय नमः। श्री गुरुभ्यो नमः। परमगुरुभ्यो नमः। परमेष्ठि गुरुभ्यो नमः। परात्पर गुरुभ्यो नमः। श्री सरस्वत्यै नमः। ह्रीं दुर्गाय नमः। नमः चण्डिकायै। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभा सद्रत्नवन्मकरकुण्डलहारभूषा दिव्यायुधोजितसुनीलसहस्रहस्ता रक्तोत्पलाभचरणा भवति परेशा। प्रातः नमामि महिषासुरचण्डमुण्ड शुम्भासुरप्रमुखदैत्यविनाशदक्षा ब्रह्मेन्द्ररुद्रमुनिमोहनशीललीलां चण्डी समस्तसुरमूर्तिमनेकरूपा प्रातः भजामि भजतामभिलाषदात्रीं दात्री समस्तजगता दुरितापहन्त्रीं संसारबन्धनविमोचनहेतुभूतां मायापरां समधिगम्य परश्च विष्णो। ॐ। ऋषिरुवाच। शक्रादया सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारिबले च देव्या तां तुष्टवु प्रणतिनम्रशिरोधरां सा वाग्विप्रहर्षपुलकोद्गमचारुदेहा देव्यायया कथमिदं जगदात्मशाक्या निःशेषदेवगणशाक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विदधातु शुभानि साना यस्या प्रभावमतुलं भगवाननन्तो ब्रह्मा हरश्च नहि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेष्वलक्ष्मि पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा सतां कुलजना प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुराक्षयकारि भूरि किं चाहवेषु चरितानि तवातियानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतु समस्तजगतां त्रिगुणापि दोषे न ज्ञायसे हरिहरादिगुणाप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत मव्याकृता हि परमा प्रकृति स्वमाद्या यस्या समाससुरता समुदीरणेन तृप्तिं प्रयाति सफलेषु मखेषु देवी स्वाहा शिवेति त्रिगुणस्य च तृप्तिहेतुरुच्चायसे त्वमत एव जने स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्मव्यस्यसे सुनियतेन्द्रियतत्त्वसारे मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषे विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्यजुषां निधान मूर्तिधरम्यपदभागवतां च साम्नां देवी त्रयी भगवती भवभावनाय वातासि सर्वजगतां परमात्रिहन्ति मेघासि देवि विदिताखिल शास्त्रसार दुर्गासि दुर्गभवसागर नौरसङ्गा श्रीकैकमारिहृदयेककृताधिवासा गौरी त्वमेव शशि। ऋषिमौलिकृतः प्रतिष्ठा। ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालम् मुद्रश्च शान्तसदृशश्च वियन्त सद्य प्राणान्मुमोच महिषास्तगदीव चित्रम् कैर्जीव्यते हि कुपितान्तकदर्शनेन। देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि। विज्ञातमेतदधुनैव यदास्तमेतत् नीतं बलं सुविपुलं महिषासुरस्य।